सज्जा परिश्रितं विघ्नं निघ्नं च ददतं विश्वक्षीणं समाक्षये। गोविंद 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 अद्य श्री भगवतो महापुरुषस्य आद्य ब्रह्मणा विजय प्राप्ते श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथम पादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः अश्विन्नमर्तमानि व्यवहारके चान्द्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये श्री क्रोधी नाम संवत्सरे उत्तरायणे ग्रीष्मशशिर ऋतु माघमासे शुक्लपक्षे एकादश्यायां वासरः वासरस्तु स्थिरवासरस्तायां मृगशिरा नक्षत्रयुक्तायां शुभ नक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ श्री भगवताज्ञाय भगवत्कैंकर्य रूपं श्रीमन्नारायण प्रीत्यर्थं श्री भोग श्रीनिवास समेत श्री पद्मावती दिव्य श्री चरणारविंदयोः राजराष्ट्र अभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं सर्वेषां महाजनानां क्षेमस्थैर्य वीर्य विजय आयुरारोग्य अष्ट ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्वेद फल पुरुषार्थ सिद्ध्यर्थं इष्टकाम्यार्थ सिद्ध्यर्थं मनोवांछता फल पुण्य फल सिद्ध्यर्थं राजद्वारे सर्वकार्य श्री पद्मावती परिपूर्ण कटाक्ष सिद्ध्यर्थं श्री पद्मावती दिव्य श्री चरणारविंदयोः प्रातः काल कल्याणोत्सवांग आचार्य मुखेन कारयिष्ये।
धिया पुनन्तु विश्व आयवः जातवेद पवित्रवद पवित्रेण पुनाहिमा शुक्रेण देवदेद्यते अग्ने क्रत्वा क्रतो गुम्रणो यत् पवित्रमर्चुषे अग्ने विदतमन्तरा ब्रह्मतेन पुणेमहे उभाभ्याम् देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुणेमहे वैश्वदेवे पुणते देव्यागात् यस्यैवत्वेस्तन्वो वेदभ्रष्टाः तया मदन्तस्तथमाद्येषु वयज्ञस्यामपतयोरेण वैश्वानरो रश्मिभिर्मा पुनादो वातप्राणेन शिरोमयो भोः द्यावा पृथिवी पयसा वयोभिर्दतापरियज्ञेयमापुनीतां बृहद्भिः सवितस्त्रिभिः हरिषष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमा येन देव अपुनता येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुणेमहे पावमानेरध्यते ऋषिभिः सम्भृतगुं रसं सर्वगुं सपूतमश्नाति स्वदितं मातरिश्वना पावमाने तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमाने स्वस्त्ययनेः सुदुघाहि पयस्वतीः ब्राह्मणेष्वमृतगं हितं पावमानेर्दिशन्तु नः कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्त्ययनेः सुदुघाहि घृतश्चुतः ऋषिभिः सम्भृतो रसः येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयम् सह मा पुनातु सोमः स्वस्त्या वरुणः समीच्य यमो राजा प्रभृदाभिः पुनातु मा मोर्जयन्त्या पुनातु भूर्भुवस्सुवः तच्छयोरावृणीमहे दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् विपदे षट्चतुष्पदे ॐ शान्तिः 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 शुक्रमृतमायुष्पायुर्मे पाहि देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां वोष्णहस्ताभ्यामाददे इमामगृभ्रं रशनामृतस्य पूर्वायुष विदथेषु कव्या सा नोः अस्मिन् तुदा बभूवरुतस्य सामन्सरमारपन्ते अभिधासि भुवा नमसि यन्दासे धर्ता सत्त्वमग्निं वैश्वानरज्ञं सप्राधसङ्गच्छ स्वाहा कृतस्वगात्वा देवेभ्यः प्रजापतये ब्रह्मण्णश्वं भन्स्यामे देवेभ्यः प्रजापतये तेनाराध्यासं तम्बाधानदेवेभ्यः प्रजापतये तेनाराध्निः प्रजापतये त्वाजुष्टं प्रोक्षामेन्द्राग्निभ्यां त्वाजुष्टं प्रोक्षामि वायवेः त्वाजुष्टं प्रोक्षामि विश्वेभ्यः स्वादेवेभ्यो जुष्टं प्रोक्षामि सर्वेभ्यः स्वादेवेभ्यो जुष्टं प्रोक्षामि यो अर्वन्तञ्जभाग्यसदितमभ्यामेति वरोणान् परोमर्थः परश्वान् अग्नये स्वाहा सोमाय स्वाहा पामोदाय स्वाहा सवित्रे स्वाहा वायवे स्वाहा विष्णवे स्वाहा इंद्राय स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा शंकराय स्वाहा हिंग्रदाय स्वाहा क्रंदाय स्वाहा अवक्रंदाय स्वाहा प्रोथाय स्वाहा प्रप्रोथाय स्वाहा गंधाय स्वाहा घ्राताय स्वाहा निवेष्टाय स्वाहोपाविष्टाय स्वाहा संदेदाय स्वाहा वल्गदाय स्वाहा आसेनाय स्वाहा शयानाय स्वाहा स्वपादय स्वाहा जाग्रदय स्वाहा ओजादय स्वाहा प्रबोधाय स्वाहा विजृंभमाणाय स्वाहा विचृताय स्वाहा सज्ञानाय स्वाहोपस्थिताय स्वाहा जनाय स्वाहा प्रायणाय स्वाहा
यते स्वाहा धावते स्वाहोद्रावाय स्वाहोद्रोताय स्वाहा शोकाराय स्वाहा शोकृताय स्वाहा निषण्णाय स्वाहोत्थेताय स्वाहा जवाय स्वाहा बलाय स्वाहा विवर्तमानाय स्वाहा विवर्ताय स्वाहा विधोन्वानाय स्वाहा विधोताय स्वाहा शुश्रूषमाणाय स्वाहा शृण्वते स्वाहा येक्षमाणाय स्वाहेक्षिताय स्वाहा वेक्षिताय स्वाहा निमेषाय स्वाहा यदति तस्मै स्वाहा यत्पिबति तस्मै स्वाहा यन्मात्रं करोति तस्मै स्वाहा कुर्वते स्वाहा कृताय स्वाहा हिरण्यपाणिमूतये सवितारमुपह्वये सचेत्ता देवता पदं देवस्य चेतसो महेन्द्रस विदुर्हवामहे सोमादिज्ञ सत्यराधसं सोष्ठोदिज्ञ सोमते वृद्धो राधिज्ञ सवितुरे महे प्रदेवाय मते विदे राधिज्ञ सत्पादिं महे सवितारमुपह्वये आसवं देववेदये देवस्य सवितुर्मतिसवं विश्वदेव्यं धिया भगं मनामहे अग्निज्ञस्तोमेन बोधय समिधानो अमर्त्यं हव्यादेवेषु नो दधत् सह हव्यवालमर्त्य उषिग्धूतश्च नो घृतः अग्निर्धिया समृण्वते तन्त्वा घृतस्नये महे चित्राभाणो स्वर्विदं देवां आवेदये वः अग्निं दूतं पुरोदधे हव्यवाहमुपब्रुवे देवां आसादयादिह अजे जनो हि पावमानसौर्यं विधारे शक्मानापयाः गोजेरयारगृहमानः पुरं ध्या विभोर्मात्रा प्रभो पित्राश्वास्ययोस्यत्योऽसि मयो स्यर्वासि सप्तेरसि वाज्यासि वृषासि नृमणासि ययोर्नामासि शिशर्नामास्यादित्यानां पत्वान्वेः देवा आशापालायतं देवेभ्योऽश्वं मेधाय प्रोक्षेतज्ञरक्षताम् इहरन्तेरिहरामदामिह धृतेरिह स्वधृते स्वाहा काय स्वाहा कस्मै स्वाहा कथमस्मै स्वाहा स्वाहाधिमाध्येताय स्वाहा मनः प्रजापतये स्वाहा चित्तं विज्ञाताय आदित्ये स्वाहादित्ये मह्ये स्वाहादित्ये सुम्रलेखाये स्वाहा सरस्वत्यै स्वाहा सरस्वत्यै बृहत्यै स्वाहा पोष्णे स्वाहा पोष्णे प्रपथ्याय स्वाहा पोष्णे नरन्धेशाय स्वाहा सरस्वत्यै स्वाहा सरस्वत्यै पावकायै स्वाहा सरस्वत्यै बृहत्यै स्वाहा पोष्णे स्वाहा पोष्णे प्रपथ्याय स्वाहा पोष्णे नरन्धेशाय स्वाहा त्वष्ट्रे स्वाहा त्वष्ट्रे तुरेपाय स्वाहा त्वष्ट्रे पुररूपाय स्वाहा विष्णवे स्वाहा विष्णवे निभोयपाय स्वाहा विष्णवे शुभविष्णाय स्वाहा विश्वो देवस्य नेतुर्मर्तो वरेतसख्यं विश्वो रायये ध्यतिद्युं नम्रणेत पुष्यसे स्वाहा ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसे जायतामराष्ट्रे राजन्याः शूराय शव्योतिव्याधिमाहारथो जायताम् दोग्ध्रे धेनुर्वोह्ला नड्वाणाशस्सप्यः पुरं योषा विष्णुरथेष्ठा सभयो युवास्य यजाबाडस्य वीरो जायताम् कामेन कामेनः पर्जन्यो वर्षदो फलावत्यो न ओषधयः पच्यन्ताम् योगक्षेमो न कल्पताम् प्राणाय स्वाहा पाणाय स्वाहा व्यानाय स्वाहा चक्षुषे स्वाहा श्रोत्राय स्वाहा वाचे स्वाहा मनसे स्वाहा प्राच्ये दिशे स्वाहार्वाच्ये दिशे स्वाहा दक्षिणाय दिशे स्वाहार्वाच्ये दिशे स्वाहा प्रतीच्ये दिशे स्वाहार्वाच्ये दिशे स्वाहोदेच्ये दिशे स्वाहार्वाच्ये दिशे स्वाहा
ऊर्ध्वाय दिशे स्वाहार्वाच्ये दिशे स्वाहा वाच्ये दिशे स्वाहार्वाच्ये दिशे स्वाहा अभ्य स्वाहा वार्भ्य स्वाहा दगाय स्वाहा तिष्ठन्तेभ्य स्वाहा स्रवन्तेभ्य स्वाहा स्यन्दमानाभ्य स्वाहा कोप्याभ्य स्वाहा सोद्याभ्य स्वाहा धार्याभ्य स्वाहा अर्णवाय स्वाहा समुद्राय स्वाहा शरीराय स्वाहा वाताय स्वाहा धूमाय स्वाहा भ्राय स्वाहा मेघाय स्वाहा विद्योतमानाय स्वाहा स्तनयते स्वाहा अवस्फोर्जते स्वाहा वर्षते स्वाहा आववर्षते स्वाहोग्रं वर्षते स्वाहा शीघ्रं वर्षते स्वाहोद्गृह्णते स्वाहोद्गृहीत यस्वाहा प्रश्नते स्वाहा शीकायते स्वाहा पृष्वाभ्य स्वाहा ह्रादुनेभ्य स्वाहा निहाराय स्वाहा अग्नये स्वाहा सोमाय स्वाहेन्द्राय स्वाहा पृथिव्यै स्वाहान्तरिक्षाय स्वाहा दिवे स्वाहा दिग्भ्यः स्वाहा शाभ्यः स्वाहोर्व्ये दिशे स्वाहार्वाच्ये दिशे स्वाहा नक्षत्रेभ्यः स्वाहा नक्षत्रियेभ्यः स्वाहा अहोरात्रेभ्यः स्वाहा अर्धमासेभ्यः स्वाहा मासेभ्यः स्वाहा ऋतुभ्यः स्वाहा अर्तवेभ्यः स्वाहा संवत्सराय स्वाहा द्यावा पृथिवेभ्यः स्वाहा चन्द्राय स्वाहा सूर्याय स्वाहा रश्मिभ्यः स्वाहा वसुभ्यः स्वाहा रुद्रेभ्यः स्वाहा आदित्येभ्यः स्वाहा मरुद्भ्यः स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा मूलेभ्यः स्वाहा शाखाभ्यः स्वाहा वनस्पतिभ्यः स्वाहा पुष्पेभ्यः स्वाहा फलेभ्यः स्वाहौषधेभ्यः स्वाहा पृथिव्यै स्वाहा अन्तरिक्षाय स्वाहा दिवे स्वाहा सूर्याय स्वाहा चन्द्राय स्वाहा नक्षत्रेभ्यः स्वाहाभ्यः स्वाहौषधेभ्यः स्वाहा वनस्पतिभ्यः स्वाहा परिप्लवेभ्यः स्वाहा चराचरेभ्यः स्वाहा सरीसृपेभ्यः स्वाहा असावे स्वाहा वसावे स्वाहा विभुवे स्वाहा विवस्वते स्वाहा गणश्रिये स्वाहा गणपतये स्वाहा विभुवे स्वाहा धीपतये स्वाहा सूषाय स्वाहा सज्ञर्पाय स्वाहा चन्द्राय स्वाहा ज्योतिषे स्वाहा मलम्लुजाय स्वाहा दिवापतयते स्वाहा मधाय स्वाहा माधवाय स्वाहा शुक्राय स्वाहा शुचाय स्वाहा नभसे स्वाहा नभस्याय स्वाहेशाय स्वाहोर्जाय स्वाहा सहसे स्वाहा सहस्याय स्वाहा तपसे स्वाहा तपस्याय स्वाहा हसस्पतये स्वाहा वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा कृतवे स्वाहा स्वस्वाहा मूर्ध्ने स्वाहा वैष्णविने स्वाहा अन्त्याय स्वाहा अन्त्यायनाय स्वाहा भुवनाय स्वाहा भुवनस्य पतये स्वाहा धीपतये स्वाहा प्रजापतये स्वाहा कल्पताग्न स्वाहा पानो यज्ञेन कल्पताग्न स्वाहा यानो यज्ञेन कल्पताग्न स्वाहा उदानो यज्ञेन कल्पताग्न स्वाहा असमानो यज्ञेन कल्पताग्न स्वाहा चक्षुर्यज्ञेन कल्पताग्न स्वाहा श्रोत्रं यज्ञेन कल्पताग्न स्वाहा यज्ञेन कल्पताग्न स्वाहा मनो यज्ञेन कल्पताग्न स्वाहा आत्मा यज्ञेन कल्पताग्न स्वाहा पृष्ठं यज्ञेन कल्पताग्न स्वाहा ब्रह्मा यज्ञेन कल्पताग्न स्वाहा यज्ञो यज्ञेन कल्पताग्न स्वाहा ज्योतिर्यज्ञेन कल्पताग्न स्वाहा स्वार्यज्ञेन कल्पताग्न स्वाहा एकस्मै स्वाहा द्वाभ्याग्न स्वाहा शताय स्वाहैकशताय स्वाहा यष्ट्यै स्वाहा स्वर्गाय स्वाहा हिरण्यगर्भः समावर्तताग्रे भूतस्य जातः पतिरेक आसीत्
तदा धार पृथिवेन्द्यामुदे माङ्गस्मे देवाय हविषा विधेमा वयामग्रे दोषि प्रजापतये त्वाजुष्टं गृह्णाम्येष देयो न सूर्यस्ते महिमा यस्ते हन् संवत्सरे महिमासं बभूव यस्ते वाया अन्तरिक्षे महिमासं बभूव यस्ते दिवि सूर्ये महिमासं बभूव तस्मै ते महिम्ने प्रजापतये स्वाहा देवेभ्यः यः प्राणतो निमिषतो माहित्वैकैद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमा वयामग्रे दोष प्रजापतये त्वाजुष्टं गृह्णाम्येष ते योनिश्चन्द्रमास्ते महिमा यस्ते रात्रौ संवत्सरे महिमासं बभूव यस्ते पृथिव्या मग्नो महिमासं बभूव यस्ते नक्षत्रेषु चन्द्रमासि महिमासं बभूव तस्मै ते महिम्ने प्रजापतये देवेभ्यः स्वाहा निन्द्यन्त्यभ्रध्नमारुषञ्चरं दम्परे तस्थुषाः रोचं ते रोचना दिवि निन्द्यन्त्यस्य काम्या हरे विपक्षसारथे शोणाधृष्णोऽन्वाहसा यत्वातो अप अज्ञाने गन्प्रियामिन्द्रस्य दम्बम् एतग्रस्तोतरणेन पथा पुनरश्वमावर्तयासिनः वसावस्त्वाञ्जन्तु गायत्रे नच्छन्दसा रुद्रास्त्वाञ्जन्तत्रैष्टोभे नच्छन्दसा आदित्यास्त्वाञ्जन्तु जागते नच्छन्दसा भूर्भुवस्वर्लाजी छाची यज्ञे एतदन्नामत्तदेवा एतदन्नामध्य प्रजापते तस्वेदे काके चारदिगवस्विज्जायते पुनः यज्ञस्वेद्धिमस्य भेषजं किं वावपानं महत् सूर्याय काके चारदि चन्द्रमा जायते पुनः अग्निर्हिमस्य भेषजं भूमेरावपानं महत् तास्वेदासेत् पूर्वजद्यज्ञस्वेदासेत् बृहद्वयाः तास्वेदासेत् पिलिप्पिला कास्वेदासेत् पुषङ्गिला यौरा आसेत् पूर्वजत्यरश्वा आसेत् बृहद्वयाः अवेरासेत् पिलिप्पिला रात्रेरासेत् पिशङ्गिला वायुष्वा पचतैरावत्वसेदग्रे वश्चागेः न्यग्रोधश्च मसैषल्मलिर्वृद्ध्या एषस्य राज्योरुषा पट्भ्यश्चतुर्भिरेदगन् ब्रह्मा कृष्णश्च नवदनमोऽग्नये सज्ञशीतो रश्मिनारथः सज्ञशीतो रश्मिनाहयाः सज्ञसेतो अप्स्वप्सुजा ब्रह्मा सोमा पुरोगवः स्वयं वा जिज्ञस्तन्वं कल्पयस्व स्वयं यजस्व स्वयं जोषस्व महिमा तेन्येन न सन्नाशे न वा ओ एतं रेयसे न रेक्षसि देवां निदेश्य पथिभिः सुगेभिः यत्रासते सुकृतो यत्र ते युस्तत्र त्वादेव सविता धातु अग्नः पशुरासेत्तेनाः यजन्तसलोकमजयद्यस्मिन्नग्निः तते लोको भविष्यति दञ्जेष्यसि बिभैता अपः वायुः पशुरासेत्तेनाः यजन्तसलोकमजयद्यस्मिन् वायो तते लोको भविष्यति दञ्जेष्यसि बिभैता अपः सूर्यः पशुरासेत्तेनाः यजन्तसलोकमजयद्यस्मिन् सूर्याः तते लोको भविष्यति दञ्जेष्यसि बिभैता अपः प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा अम्बे अम्बिकेऽम्बालिके नमः नयति कश्चन ससत्यश्वकस्वभद्रकाङ्गाम्बिलवासिने गणानां त्वा गणपतिज्ञ हवामहे प्रियाणां त्वा प्रियपतिज्ञ हवामहे निधीनां त्वा निधिपतिज्ञ हवामहे वसो मम आहमजानि गर्भधमात्मजासि गर्भधं ता उभौ चतुरः पदः सम्प्रसारयाव स्वर्गे लोके प्रोर्वाथां मृषा वाजि हेतो धारेतो दधातु उत्सग्ध्या अवगुदब्धे समञ्चिञ्चारया वृषन् यस्त्रेणाञ्जे भोजनः यकाकौशकुन्दिकाः लगिति वञ्चते आहं दिगभे पासो निगल्गलिति धारक यको सकौशकुं तक आह लगिति वञ्चते
विवक्षत इव ते मुखमध्वार्यो मानस्त्वमभिभाथाः माता च ते पिता च ते अग्रं वृक्षस्य क्रीलतः विवक्षत इव ते मुखं ब्रह्मण्मा त्वं मादो बहो ऊर्ध्वा मे नामुच्छ्रापय गिरो भारग्हरन्निव अथास्यै मध्यमे धताग् शीते वादे पुनन्निव ऊर्ध्वमे नमुच्छ्रायता गिरो भारग्हरन्निव अथास्य मध्यमे जतो शीते वादे पुनन्निव यदस्या अग्न्युभेद्या अक्रुधोत्थोलमुपातसते मुष्का यदस्या एजतो गोषफेष कुला एव यद्देवा सोऽललामगं प्रवेष्टेमि नमावेशः सघ्नादे दृश्यते नारे सत्यस्याक्षिभुवो यथा यद्धारिणो यवमतिन पुष्टं पशुमन्यते शूद्राय दर्यजारानपोषाय धनायते यद्धारिणो यवमतिन पुष्टं बहुमन्यते शूद्रो यदर्याय जारो नपोषमनो मन्यते दधिक्रावो अकारिष ज्येष्ठोरश्वस्य वाजिनः स्वरभिनो मुखाकरत्प्रणयोज्ञाशितारिषते गायत्रे तृष्टव्यगत्यनुष्टपङ्क्त्या सह बृहत्तुष्णिः ककुप्सोचेभिः सम्यन्तु त्वा द्विपदायश्चतुष्पदास्त्रिपदायश्च षट्पदोः इच्छन्दाया सच्छन्दा सोचेभिः सम्यन्तु त्वा महानाम्न्योरेवत्यो विश्वा आशा प्रभोवारेः मैघेर्विद्युतो वाच सोचेभिः सम्यन्तु त्वा नार्यस्ते पत्न्यो लोमविचिन्वन्तु मनीषया देवानां पत्न्यो दिश सोचेभिः सम्यन्तु त्वा रजता हरेणे शेषा युजो युज्यन्ते कर्माभिः अश्वस्य वाजिनस्त्वचसि मा शम्यन्तो शम्यन्ते कुविदङ्गयवमन्तो यवञ्चिद्यथादान्त्यानुपूर्वं यो या इह एषान् कृणिः भोजनानि य बर्हिषो नमा उक्तिर्न जग्मुः कस्त्वाच्छति कस्त्वा विषा अस्ति कस्य गात्रोः निशम्यते क ऊते शमिता कविः ऋतवस्तरुदुधा पर्वशमितारो विषा असतो संवत्सरस्य तेजसा शमेभिः सम्यन्तु त्वा अर्धमासाः परो अग्नेशिते मासा आच्छन्त शम्यन्तः अहोरात्राणि मरुतो विलिष्टज्ञसोदयन्तु ते देव्या अध्वर्यवस्पाच्छन्त विचाशासत गात्राणि पर्वशस्ते शिमाः कृण्वन्तु शम्यन्ते द्योस्ते पृथिव्यन्तरिक्षं वायुश्छिद्रं प्रणोतु ते सूर्यस्ते नक्षत्रे सह लोकं कृणोतु साध्व्या शन्ते परेभ्यो गात्रेभ्यः शमस्तवरेभ्यः शमस्थभ्यो मज्जभ्यः शम्बस्तु तन्वैतवा कस्वेदेकाके चारोदेकवस्विज्जायते पुनः यज्ञस्वेद्धिमस्य भेषजं किं वावपानं महते सूर्य एकाके चारोदि चन्द्रमाः जायते पुनः अग्निर्हिमस्य भेषजं भौमेरावपानं महते यज्ञस्वेत्सूर्य समञ्जोतिः किज्ञसमुद्रसमग्नसराः यज्ञस्वपृथिव्यै वर्षे यः कस्य मात्रा न विद्यते ब्रह्मसूर्य समञ्जोतिर्द्यौ समुद्रसमग्नसराः इन्द्रः पृथिव्यै वर्षे यान्वोस्तुमात्रा न विद्यते पृच्छामि त्वा चितये देव सखयदि त्वमत्र मनसा जगन्था येषु विष्णुस्त्रिषु पदेष्वेष्टस्तेषु विश्वं भुवनमाविवेश अभितेषु त्रिषु पदेष्वस्मि येषु विश्वं भुवनमाविवेश सद्यः पर्येमे पृथिवी मुदद्यामे केनाङ्गेन दिवो अस्य पृष्ठं केष्वन्तः पुरुष आविवेशकान् यन्तः पुरुषे अर्पेतानि एतद्ब्रह्मण्युपवल्हामसि त्वाकिज्ञस्मिन्नः प्रतिवोचास्यत्र पञ्चस्वन्तः पुरुष आविवेशतान् यन्तः पुरुषे अर्पेतानि एतत्त्वात्र प्रतिमन्वानो अस्मिन् मायया भवस्युत्तरो मत् कास्वेदासेत् पूर्वजत्यः किज्ञस्वेदासेत् बृहद्वयाः कास्वेदासेत् पिलिप्पिला कास्वेदासेत् शङ्गिला
द्यौरासेत् पूर्वचित्यरश्वा आसेत् बृहद्वयाः अवीरासेत् पिलिप्पिलारात्रिरासेत् पुषङ्गिला काये मरे पुषङ्गिला काये कुरपुषङ्गिला कये स्कन्दामर्षति कयें पन्थां विसर्पते अजारे पुषङ्गिला श्वावित्कोरपुषङ्गिला शश आस्कन्दामर्षत्य हि पन्थां विसर्पते कत्यस्य विष्ठा कत्यक्षराणि कति होमास कति धासमिद्धः यज्ञस्य त्वा विदधा पृच्छामात्र कति होतार्दृशो यजन्ते षडस्य विष्ठा शतमक्षराण्यशेतर्होमा समिधो तिस्रः यज्ञस्य ते विदधा प्रब्रवीमि सप्तहोतार्दृशो यजन्ते को अस्य वेद भुवनस्य नाभ्यङ्गोऽद्या वा पृथिवी अन्तरिक्षम् कस्वोऽर्क्यस्य वेद बृहतो जनित्रङ्को वेद चन्द्रमा संयतो जोः वेदाहमस्य भुवनस्य नाभिं वेदद्या वा पृथिवी अन्तरिक्षम् वेद सूर्यस्य बृहतो जनित्रमथो वेद चन्द्रमा संयतो जोः पृच्छामि त्वा परमन्तं पृथिव्याः पृच्छामि यत्र भुवनस्य नाभिः पृच्छामि त्वा वृष्णो अश्वस्य रेतः पृच्छामि वाचः परमं यो माम् इयं वेदः परो अन्तः पृथिव्या अयं यज्ञो भुवनस्य नाभिः अयज्ञ सोमो वृष्णो अश्वस्य रेतो ब्रह्मायं वाचः परमं यो माम् शुभो स्वयंभोः प्रथमोऽन्तर्माहत्यार्णवे तदेह गर्भा मृत्युयं यतो जातः प्रजापतिः होता यक्षत् प्रजापतिज्ञ सोमस्य महिम्नः जुषतां पिबतु सोमज्ञहोतर्यजां प्रजापतेन त्वदेतान्यन्यो विश्वा रूपाणि परिता बभूव यत्कामास्ते जुहमस्तन्नो अस्तु त्वयज्ञस्यामपतयोरयीणाम् ॐ प्रजापतिर्विश्वेभ्यो देवेभ्यः विश्वे देवा बृहस्पतये बृहस्पतिर्ब्रह्मणे ब्रह्मभूर्भुवस्सुवः बृहस्पतिर्देवानां ब्रह्मा अहं मनुष्याणां बृहस्पते यज्ञं गोपाय इदं तस्मै हर्म्यं करोमि यो वो देवाश्चरति ब्रह्मचर्यं मेधावी दिक्षु मनसा तपस्वी अन्तर्दूतश्चरति मानुषीषु चतुष्शिखण्डा युवतिः सुपेशा आह धृतप्रतीका भुवनस्य मध्ये मर्मृज्यमाना महते सौभगाय मह्यं धुक्ष्वयजमानाय कामान् भूमिर्भूत्वा महिमानं पुपोष ततो देवी वर्धयते पयागुंसि यज्ञिया यज्ञं विचयन्ति शञ्च ओषधीराप इह शक्वरीश्च यो मा हृदा मनसा यश्च वाचा यो ब्रह्मणा कर्मणा द्वेष्टि देवाः यः श्रुतेन हृदयेनेष्णता च तस्य इन्द्रवज्रेण शिरश्छिनद्मि ऊर्ना मृदुप्रथमानग्स्योनं देवेभ्यो जुष्टगं सदनाय बर्हिः सुवर्गे लोके यजमानगं हि धेहि मान्नाकस्य पृष्ठे परमे व्योमन् चतुष्शिखण्डा युवतिः सुपेशा आह घृतप्रतीका वयुना निवस्ते सा स्तीर्यमाणा महते सौभगाय सा मे धुक्ष्वयजमानाय कामान् शिवा च मे शग्मा चैधि स्योना च मे सुषदा चैधि ऊर्जस्वती च मे पयस्वती चैधि
इषमूर्जं मे पिन्वस्व ब्रह्मतेजो मे पिन्वस्व क्षत्रमोजो मे पिन्वस्व इषं पुष्टिं मे पिन्वस्व आयुरन्नाद्यं मे पिन्वस्व प्रजां पशून् मे पिन्वस्व अस्मिन् यज्ञ उपभूय इन्नु मे अविक्षोभाय परिधीन् दधामि धर्ता धरुणो धरीयान् अग्निर्द्वेषागंसि निरितोऽनुदातै विच्छिनत्मि विधृतेभ्यागं सपत्नान् जातान् भ्रातृव्यान् ये च जनिष्यमाणाः इषो यन्त्राभ्यां विधमाम्येनान् अहग्गस्वानामुत्तमोऽसानि देवाः इषो यन्त्रेऽनुदमाने अरातिं विश्वं पाप्मानममतिं दुर्मरायुं सीदन्ती देवी सुकृतस्य लोके धृती इस्थो विधृती स्वधृती प्राणान् मयि धारयतं प्रजां मयि धारयतं पशून् मयि धारयतम् अयं प्रस्तर उभयस्य धर्ता धर्ता प्रयाजानामुतानुयाजाना सदाधारसमिधो विश्वरूपाः तस्मिन् सृचो अध्यासादयामि आरोहपथो जुहुदे भयानान् यत्र ऋषयः प्रथमजाये पुराणाः हिरण्यपक्षा जिरासंभृताङ्गा वहासिमा सुकृतां यत्र लोकाः अवाहं बाध उपभृता सपत्नान् जातान् भ्रातृव्यान् ये च जनिष्यमाणाः दोहै यज्ञगं सुदुघामिव धेनुम् अहमुत्तरो भूयासम् अधरे मत्सपत्ना आह यो मा वाचा मनसा दुर्मरायुः हृदारातीयादभिदासदग्ने इदमस्य चित्तमधरन् ध्रुवाया आह अहमुत्तरो भूयासम् अधरे मत्सपत्ना आह ऋषभोऽसि शाक्वरः घृताचीनागुं सूनुः प्रियेण नाम्ना अप्रिये सदसि सीद स्यो नो मे सीद सुषदः पृथिव्याम् प्रथयि प्रजया पशुभिस्तु वर्गे लोके दिवि सीद पृथिव्यामन्तरिक्षे अहमुत्तरो भूयासम् अधरे मत्सपत्ना आह यज्ञस्थाली घृतस्य पूर्णा अच्छिन्नपया शतधार उत्सः मारुतेन शर्मणा दैव्येन यज्ञोऽसि सर्वतः श्रितः सर्वतो मा भूतं भविष्यच्छ्रयताम् शतं मे सन्त्वाशिषः सहस्रं मे सन्तु सूनृताः इरावतीः पशुमतीः प्रजापतिरसि सर्वतः श्रितः सर्वतो मां भूतं भविष्यच्छ्रयताम् शतं मे सन्त्वाशिषः सहस्रं मे सन्तु सूनृताः इरावतीः पशुमतीः इदमिन्द्रियममृतं वीर्यम् अनेनेन्द्राय पशवो चित्सन् येन देवा अवतोपमा इहेष मूर्ध्यै यशः सह ओजः सनेयम् श्रुतं मयि श्रयताम् यत्पृथिवीमचरत्तत्प्रविष्टम् येनासिञ्चद्बलमिन्द्रे प्रजापतिः इदं तच्छुक्रं मधुवाजिनीवत् येनोपरिष्टादधिनोन्महेन्द्रं दधिमान्धिनोतु अयं वेदः पृथिवीमन्वविन्दत् गुहासतीङ्गहने गह्वरेषु सविन्दतु यजमानाय लोकम् अच्छिद्रं यज्ञं भूरि कर्मा करोतु अयं यज्ञः समसदद्धविष्मान् ऋचासां नायजुषा देवताभिः तेन लोकान् सूर्यवतो जयेम इन्द्रस्य सख्यममृतत्वमस्याम् यो नः कनीय इह कामयातै अस्मिन् यज्ञे यजमानाय मह्यम् अपतमिन्द्राग्निभुवनान्नुदेताम् अहं प्रजां वीरवतीं देय अग्ने वाजजित् वाजन्त्वा सरिष्यन्तम् वाजञ्जेष्यन्तम् वाजिनं वाजजितं वाजजित्यायै सम्मार्ज्मि अग्निमन्नादमन्नाद्याय उपहूतोऽद्यौः पिता उपमान्द्यौः पिता ह्वयताम् अग्निराग्निध्रात् आयुषे वर्चसे जीवात्वै पुण्याय उपहूता पृथिवी माता उपमां माता पृथिवी ह्वयताम् अग्निराग्निध्रात् आयुषे वर्चसे जीवात्वै पुण्याय मनो ज्योतिर्जुषतामाज्यम् विच्छिन्नै यज्ञगं समिमन् दधातु बृहस्पतिस्तनुतामिमन्नः विश्वे देवा इह मादयन्ताम् यन्ते अग्न आवृश्चामि
अहं वा क्षिपितश्चरन् प्रजाञ्च तस्य मूलञ्च नीचैर्देवानिवृश्चत अग्नेयो नोऽभिदासति समानो यश्च निष्ट्यः इध्नस्येव प्रक्षायतः मातस्योच्छेषि किञ्चन यो मां द्वेष्टि जातवेदः यञ्चाहन्वेष्मि यश्च मां सर्वागस्तानग्ने सन्दः यागिश्चाहन्वेष्मि ये च माम् अग्ने वाजजित् वाजन्त्वा ससर्वागुंसं वाजञ्जिगिवागुंसं वाजिनं वाजजितं वाजजित्यायै सम्मा अर्ज्मि अग्निमन्नादमन्नाद्याय वेदिर्बरिहिष्टुतगं हविः इद्मः परिधयस्तृचः आज्यं यज्ञरुचो यजुः याज्य अष्टवषट्काराः सम्मे सन्नतयो नमन्तान् इद्मसन्नहने हुते दिवः क्षीलोपततः पृथिव्या अध्युत्थितः तेन सहस्रकाण्डेन विशन्तगं शोचयामसि विशन्मे बहुशोचतु ओषधेमो अहगं शुचं यज्ञनमस्ते यज्ञ नमो नमश्च ते यज्ञ शिवेन मे सन्तिष्ठस्व स्योनेन मे सन्तिष्ठस्व सुभूतेन मे सन्तिष्ठस्व ब्रह्मवर्चसेन मे सन्तिष्ठस्व यज्ञस्यर्धिमनुसन्तिष्ठस्व उपते यज्ञ नमः उपते नमः उपते नमः त्रिष्फलीक्रियमाणानां योऽन्यङ्गो अवशिष्यते रक्षसां भागधेयम् आपस्तत्प्रवहतादितः उलूखले मुसले यच्चशूर्पे आशिष्टे सदृशदि यत्कपाले अवपृशो विपृशः संयजामि विश्वे देवा हविरिदञ्जुषन्तां यज्ञे या विपृशः सन्ति बह्वीः अग्नौ ताः सर्वाः स्विष्टाः सुहुता जुहोमि उद्यन्नद्यमित्रमः सपत्ना अन्मे अनीनशः दिवैनान् विद्युता जहि निम्रोचन्नधरान् कृधि उद्यन्नद्य विनो भज पिता पुत्रेभ्यो यथा दीर्घायुत्वस्य हेशिषे तस्य नो देहि सूर्य उद्यन्नद्यमित्रमः आरोहण्नुत्तरान् दिवं हृद्रोगं मम सूर्य हरिमाणं च नाशय शुकेषु मे हरिमाणं रोपनाकासु दध्मसि अथो हारिस्रवेषु मे हरिमाणं निदध्मसि उदगादयमादित्यः विश्वेन सहसा सह विशन्तं मम रन्धयन् मो अहन्विषतो रथं यो नः शपादशपतः यश्च नः शपतः शपात् उषाश्च तस्मै निमृच्च सर्वं पापं समूहता यो नः सपत्नो योरनः मर्तोऽभिदासति देवाः इध्नस्येव प्रक्षायतः मातस्योच्छेषि किञ्चन अवसृष्टः परापत शरो ब्रह्मसगंसितः गच्छामित्रान् प्रविश मैषां कञ्चनोच्छिषः संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् सङ्कल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागिस्तेजस्वानातपड्गिस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
సొలవక చూచేటి చూపులివి, సొలవక చూచేటి చూపులివి. చిలుకుల మొల్లల శేషలు మీలో, చిలుకుల మొల్లల శేషలు మీలో నలుగడ ముసి ముసి నవ్వులివి, నలుగడ ముసి ముసి నవ్వులివి, నలుగడ ముసి ముసి నవ్వులివి. కందువ మీనిచ్చ కళ్యాణమునకు అందములాయను అదననివి, అందములాయను అదననివి, అందములాయను అదననివి, అందములాయను అదననివి. తామర శేషలు తలకొని మీకును మోము మోమురయు ముద్దులివి, తామర శేషలు తలకొని మీకును మోము మోమురయు ముద్దులివి, మోము మోమురయు ముద్దులివి. సేమంతి శేషలు చెలియకు నీకును, సేమంతి శేషలు చెలియకు నీకును చేమిరి గోళ చనకులివి, చేమిరి గోళ చనకులివి, చేమిరి గోళ చనకులివి. కందువ మీనిచ్చ కళ్యాణమునకు అందములాయను అదననివి. పశ్య రమతిః పనిష్ఠా ఋతం వరిశిష్టం అమృతాయాన్యాహుః సూర్యో వరిష్ఠో అక్షభిర్విభాతి అనుద్యావా పృథివీ దేవపుత్రే దీక్షాసి తపసో యోనిః తపోసి బ్రహ్మణో యోనిః బ్రహ్మాసి క్షత్రస్య యోనిః క్షత్రమస్యుర్తస్య యోనిః ఋతమసి భూరారభే శ్రద్ధాం మనసా దీక్షాం తపసా విశ్వస్య భువనస్యాధిపత్నీం సర్పే కామా యజమానస్య సంతు వాతం ప్రాణం మనసాన్వారభామహే ప్రజాపతిం యో భువనస్య గోపాః స నో మృత్యోస్త్రాయతాం పాత్వగంహసః జ్యోగ్జీవాజరామషీమహి ఇంద్రశాక్వరగాయత్రీం ప్రపద్యే తాంతే యునజ్మి ఇంద్రశాక్వరత్రిష్టుభం ప్రపద్యే తాంతే యునజ్మి ఇంద్రశాక్వరజగతీం ప్రపద్యే తాంతే యునజ్మి ఇంద్రశాక్వరానుష్టుభం ప్రపద్యే తాంతే యునజ్మి ఇంద్రశాక్వరపంక్తిం ప్రపద్యే తాంతే యునజ్మి ఆహం దీక్షామరుహమృతస్య పత్నీం గాయత్రేణ ఛందసా బ్రహ్మణా సత్యమృతే ధాయి ఋతం చ మే సత్యం చాభూతాం జ్యోతిరభూవగం సువరగమం సువర్గం లోకన్నాకస్య పృష్ఠం బ్రహ్మస్య విష్టపమగమం. ఓం యో దీక్షామతిరేచయతి సప్తాహం ప్రచరంతి సప్తవైశీర్షణ్యాః ప్రాణాః ప్రాణాదీక్షా ప్రాణైరేవ ప్రాణాన్ దీక్షామవరుంధే పూర్ణాహుతిముత్తమాంజుహోతి సర్వం వై పూర్ణాహుతిః సర్వమేవాప్నోతి అథో ఇయం వై పూర్ణాహుతిః అస్యామేవ ప్రతితిష్ఠతి. ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణుః ప్రచోదయాత్ స్వాహా. ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీః ప్రచోదయాత్ స్వాహా.
సంతోషించితివి నిన్ను చల్లగా పెండ్లాడితివి. మురపైన జానడవు ఒక్కడవే ఇంతటికి గురి, నీ వలుపులైతే కోటాన కోటి. మురపైన జానడవు ఒక్కడవే ఇంతటికి గురి, నీ వలుపులైతే కోటాన కోటి. పరపుపై చూచితేను 16,000 దేవుళ్ళు, పరపుపై చూచితేను 16,000 దేవుళ్ళు. ఎరగము నీ మహిమలు ఏమనేమో నిన్నును, ఎరగము నీ మహిమలు ఏమనేమో నిన్నును. సంతోషించితివి నిన్ను చల్లగా పెండ్లాడితివి, ఇంతటి వాడవైతివి ఏమనేమో నిన్నును. సంతోషించితివి నిన్ను చల్లగా పెండ్లాడితివి. మొలసితేను కతెను పురమెక్కించుకొందుము, పిలిచి ఒకతెనెత్తి పెట్టుకొందుము. మొలసితేను కతెను పురమెక్కించుకొందుము, పిలిచి ఒకతెనెత్తి పెట్టుకొందుము. తలుపు తెరచితేను దండనెల్లా గొల్లెతాయి, తలుపు తెరచితేను దండనెల్లా గొల్లెతాయి. ఇలా నిన్ను గెలువలేము ఏమనేమో నిన్నును, ఇలా నిన్ను గెలువలేము ఏమనేమో నిన్నును. సంతోషించితివి నిన్ను చల్లగా పెండ్లాడితివి, ఇంతటి వాడవైతివి ఏమనేమో నిన్నును. సంతోషించితివి నిన్ను చల్లగా పెండ్లాడితివి.
विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।